आज एकादशी के पावन पर्व पर भगवान विष्णु के 1000 नामों का पाठ जगत कल्याण के लिए और भक्तों के भक्ति प्राप्ति के निमित्त इस भावना से पंडित विश्वनाथ प्रसाद मिश्रा पुजारी मानव मात्र के कल्याण के लिए भगवान विष्णु के सहस्त्र नामों का पाठ आज एकादशी महापर्व में करते हुए सभी मानव के हित में यह प्रस्तुत करते हैं नामावली। तो विश्वं विष्णुर्वषट्कारु भूत भव्य भवत् प्रभु भूत कृत भूत भक्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगिविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निर्विव्यक्तयः शम्भवो भामनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टाः स्थिरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिक्कुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृथा कपिर्मेयात्मा सर्वयोगविनिःश्रता वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृतः शाश्वतः स्थाणुर्वरारुः महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षा सुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टो चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जिता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिर्रूजितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः विद्यु वैद्या सदा योगी वीरः माधवो मधु
अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृढः महीश्वासु महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता संधिमान् स्थिरः अजो दुर्स्पर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषास्राग्भि वाचस्पतिरुदारधी अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपातो आवर्तनो निवृत्तात्मा संव्रता संप्रमर्दनः अह संवर्तको वनिर्नीलोधरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृता साधुर्जह्नुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्टा शिष्टकृच्छिचुः सिद्धार्था सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः व्रसाहि व्रसभू विष्णुर्व्रसपरवा व्रसोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाङ्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपो श्रीपिबीष्टा प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धास्पक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशिबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मो पराक्रमः भूतभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजितो इष्टो अभिष्टः शिष्टेष्टः शिखण्डी नहुषो व्रसः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिर्धिष्ठानो प्रमत्तः प्रतिष्ठितः स्कंदः स्कंधरो धुर्यो वरदो बाहुवाहना वासुदेवो बृहद्भानुरादिदेवा पुरन्दरः अशोकस्तारणस्तारः शूरः सौर्यजनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मोनिभीक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महरिद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयोग्यो हरिर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः
भिक्षरुरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः। उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थाना संस्थाना स्थानदो ध्रुवः परिवृद्धि परमसृष्टुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथो धूक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्ताराय स्थारुणाथाणुः प्रमाणं बीजमव्ययम् अर्थोऽयनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णा स्तविष्टर्भरो यो महामखः नक्षत्रनेमिर्नक्षत्री क्षम क्षामः समीहनः यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान उत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सवसु व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मवृद्धर्मी सदा वक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणां गवस्तनेमि सत्तस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवभूद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतवृद्धो भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुषोजित् पुरुषोत्तमः विनयो जयः सत्यसन्धानो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोऽयमित विक्रमः अम्भो निरिधरस्तात्मा महूदधियोऽन्तकः अजो महार्वः स्वाभाव्यूजिता मित्रा प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीरसाध्यक्षो महाशृङ्गकृताङ्कृतः महाबराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः विधा स्वाङ्गचितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारुणो वृक्षः पुष्कराक्षो महामना भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णुर्गदिता सत्तमः सुधन्वा खड्गपरुशर्दारुणो द्रविणप्रदः दीपिस्पृशव्यासु वाचस्पतिर्यो निजः त्रिसामा सामगः सामः निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः सृष्टः कुमुदः कुलवेलेशयः गोहितो गोपतिर्गोप्ता व्रसभाक्षो व्रसप्रियः
अनिवर्ति निवृत्तात्मा संक्षिप्ता चेम कृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः उदीर्णः सर्ततश्चक्षुर्नीशा शाश्वतस्थितरः भूषय भूषण भूतिर्विशुकाशोकनाशनः अर्चिस्मार्चिकुम्भो विशुद्धात्मा विशूधनः अनिरुद्धो प्रतिरथा प्रद्युम्नो अमितविक्रमः कालनेमि निहावीरा सौरी सूरुजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः अस्तवप्रियः स्तोत्रं स्तुतिः स्तुतारणप्रियः पूर्णः पूरयिता पुण्या पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो यधुश्रेष्ठा सन्निवासा सुयामुनः भूता वासु वासुदेवः सर्वानुनिलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति सताननः एको नैकः सवः कः किं यत्पदत्तन्नमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषयः शून्यो घ्रताशीरश्चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो व्रसो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपातो समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तर्जवर्धनः इंद्रकर्मा महाकर्मः कृतकर्मा कृतागमः उद्भवा सुंदरो सुन्दूरत्नाभा सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी जयन्तः सर्वविजयी सुवर्णांग बिंदुभुक्षोभ्या
सर्ववागीश्वरीश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः मुकुन्दः कुमुदः कुन्दरः कुन्दः पर्जन्या पावनो अनिलः अमृतासो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रूधो दुम्बरो यस्वस्थत्राणुरान्धि निषूदनः सहस्रार्ची सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघो अचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कुशः स्थूलो गुणभृन्निर्गुणो महान् अद्रतः संध्रतः स्वायस्यः प्राग्वंशो वंशवर्धनः भारकृद्भरितो योगी योगी सा सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वसहु नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हुः प्रियकृत्प्रीतिवर्धनः विहाय स्थगितर्ज्योतिः सुरुचिर्वृत्तिविभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो भुक्त भुक्भोक्ता सुखदो नैकयोग्रजः अनिर्विण्ण सदा मरति लोकाधिष्ठानमुद्भूतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुंडली चक्री विक्रम्यूर्जित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्धत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तु जीवनः पर्युपस्थितः अनन्तरूपो अनन्तशिर्विजयतन्तुर्भायापः चतुरम्भूगभीरात्मा विदिषु व्याधिषु दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तुरस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञयुग्याग साधनः यज्ञान्तकृद्यज्ञयुह्यन्मन्मान्नाद एव च आत्मयोनि स्वयं जातु वैकानः सामगायनः देवकी नन्दनः सृष्टा क्षितिसा पापनाशनः
शंख भ्रन्नंद की चक्री सारंग धन्वा गदाधर रथांग पाणि रक्षोभ्या सर्व प्रहरणायुध सर्व प्रहरणायुध सर्व प्रहरणायुध इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम सहस्रम दिव्यानां शीर्षेण प्रकीर्तितम् या इदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सुमुक्तिः च मानवः वेदान्तगो ब्राह्मणः साक्षात् क्षत्रियो विजयी भवेत् वैश्योधन वृद्धा साक्षूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थी चार्थमाप्नुयात् कामानयाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदुत्थाय शुचिस्तव गतवान् सः सहस्रं वासुदेवस्य नामेतत् प्रकीर्तयेत् यः यशः प्राप्नोति विपुलं ज्ञाति प्राधानमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति योत्तमम् ना भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरूपो द्युतिमान् बलमरूपो गुणान्वितः। बोलो वृंदावन बिहारी लाल की जय। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतामन्नु आपदः। बोलो विष्णु भगवान की जय।